प्रिय छात्राः सुप्रभातं। प्रातःकालीन रमणीयवेलायां देववाण्याः वादने देववाण्याः कक्षायां भवतां सर्वेषां छात्राणां हार्दिकं स्वागतम् अभिनन्दनं च। प्रिय छात्राः, साम्प्रतं संस्कृतसम्भाषणं प्रचलति कक्षायाम्। अद्य अहं तव समक्षे भगवतः श्रीकृष्णस्य जन्मोत्सवम् उपलक्ष्ये संस्कृतसम्भाषणं करिष्यामि। अस्मिन् कार्यक्रमे सर्वे छात्राः सम्मिलिताः भविष्यन्ति, सहभागितां च करिष्यन्ति। प्रथमः प्रश्नः अस्ति, साम्प्रतं कः हिंदी मासः प्रचलति? साम्प्रतं कः हिंदी मासः प्रचलति? आराध्या त्वम् उत्तिष्ठ, कथय च। संस्कृतभाषायाम् उत्तरं देहि। आराध्या उत्तिष्ठति, कथयति च। शोभनम्, अतीव शोभनम्। आराध्या कथयति, गुरुदेव साम्प्रतं भाद्रपदमासः प्रचलति। शोभनम्, भाद्रपदमासः साम्प्रतं प्रचलति। द्वितीयः प्रश्नः अस्ति, भाद्रपदमासे कः पक्षः प्रचलति? भाद्रपदमासे कः पक्षः प्रचलति? पूर्णिमा त्वम् उत्तिष्ठ, उच्चस्वरेण कथय च। उत्तिष्ठ, संकोचं मा कुरु। शोभनं, पूर्णिमा कथयति, भो गुरुदेव भाद्रपदमासे कृष्णपक्षः प्रचलति। द्वे पक्षे भवतः, प्रथमः कृष्णपक्षः, द्वितीयः शुक्लपक्षः। तो साम्प्रतं भाद्रपदमासे कृष्णपक्षः प्रचलति। शोभनं, पूर्णिमा शोभनम्। तृतीयं प्रश्नम् अस्ति, अद्य भाद्रपदमासस्य कृष्णपक्षस्य का तिथिः? अद्य भाद्रपदमासस्य कृष्णपक्षस्य का तिथिः? कः छात्रः अस्य उत्तरं दास्यति? कथय। सुरम्या त्वम् उत्तिष्ठ, अस्य प्रश्नस्य उत्तरं देहि। प्रश्नः अस्ति, अद्य भाद्रपदमासस्य कृष्णपक्षस्य का तिथिः? अतीव सरलः प्रश्नः अस्ति। शोभनं सुरम्या शोभनं। सुरम्या कथयति, भो गुरुदेव अद्य भाद्रपदमासस्य कृष्णपक्षस्य अष्टमी तिथिः अस्ति। शोभनम्, अतीव शोभनम्। अग्रिमः प्रश्नः अस्ति, अस्याः तिथेः किं महत्त्वम्? अर्थात भाद्रपदमासस्य कृष्णपक्षस्य अष्टम्याः तिथेः किं महत्त्वम्? कः छात्रः अस्य उत्तरं दास्यसि? कथय। शोभनम्, अतीव शोभनम्। अनुपमा कथयति, भो गुरुदेव अस्याः तिथेः विशेषमहत्त्वम् अस्ति। किं महत्त्वम् अस्ति? विशेषमहत्त्वम् अस्ति। अस्यां तिथौ भगवतः श्रीकृष्णस्य जन्मोत्सवः भवति। शोभनं, भाद्रपदमासस्य कृष्णपक्षस्य अष्टम्याः तिथौ भगवतः श्रीकृष्णस्य जन्मोत्सवः भवति। शोभनम्, अनुपमा अतीव शोभनम्। अग्रिमः प्रश्नः अस्ति, भगवतः श्रीकृष्णस्य जन्म कस्मिन् युगे अभवत्? भगवतः श्रीकृष्णस्य जन्म कस्मिन् युगे अभवत्? अतीव सरलः प्रश्नः। उपमन्यु त्वम् उत्तिष्ठ, कथय च। कथय, उच्चस्वरेण कथय, संकोचं विहाय कथय। शोभनम्, अतीव शोभनम्। उपमन्युः कथयति, भो गुरुदेव भगवतः श्रीकृष्णस्य जन्म द्वापरयुगे अभवत्। भगवतः श्रीकृष्णस्य जन्म कस्मिन् युगे अभवत्? द्वापरयुगे अभवत्। शोभनम्, अतीव शोभनम्। तिष्ठ उपमन्यु, तिष्ठ। अग्रिमः प्रश्नः अस्ति, विश्रुतस्य कृते। विश्रुत त्वम् उत्तिष्ठ। प्रश्नः अस्ति, भगवतः श्रीकृष्णस्य जन्म कुत्र अभवत्? विश्रुत त्वं कथय, अस्य उत्तरं देहि। भगवतः
श्रीकृष्णस्य जन्म कुत्र अभवत्? शोभनम् अतीव शोभनं विश्रुतः कथयति भो गुरुदेव भगवतः श्रीकृष्णस्य जन्म मथुरायां कारागारे अभवत्। शोभनम् अतीव शोभनं भगवतः श्रीकृष्णस्य जन्म कुत्र अभवत्? मथुरायाम् अभवत्, कारागारे अभवत्। शोभनम् अतीव शोभनं तिष्ठ विश्रुत तिष्ठ। अग्रिमः प्रश्नः अस्ति तस्य मातुः नाम किम् आसीत्? भगवतः श्रीकृष्णस्य मातुः नाम किम् आसीत्? अश्वत्थ त्वम् उत्तिष्ठ। उत्तिष्ठ, लज्जां विहाय उत्तिष्ठ। अस्य उत्तरं देहि। प्रश्नम् अस्ति तस्य मातुः किं नाम आसीत्? भगवतः श्रीकृष्णस्य मातुः नाम किम् आसीत्? शोभनम् अतीव शोभनं कथयति यत् भगवतः श्रीकृष्णस्य मातुः नाम देवकी आसीत्। भगवतः श्रीकृष्णस्य नाम देवकी आसीत्। अश्वत्थः सत्यं वदति, सत्यं कथयति। शोभनम् अश्वत्थ, शोभनं तिष्ठ। अग्रिमः प्रश्नः कृत्तिकायाः कृते। कृत्तिका उत्तिष्ठ। प्रश्नः अस्ति तस्य पितुः नाम किम् आसीत्? भगवतः श्रीकृष्णस्य पितुः नाम किम् आसीत्? कृत्तिका उच्चस्वरेण कथय। शोभनं कृत्तिका कथयति भो गुरुदेव भगवतः श्रीकृष्णस्य पितुः नाम वसुदेवः आसीत्। वसुदेवः आसीत्। शोभनम् अतीव शोभनम्। अग्रिमः प्रश्नः सुवर्णायाः कृते। सुवर्णा उत्तिष्ठ। प्रश्नम् अस्ति यशोदा का आसीत्? माता यशोदा का आसीत्? तस्य परिचयं ददतु। कथय, उच्चस्वरेण कथय। शोभनं सुवर्णा कथयति भो गुरुदेव यशोदा भगवतः श्रीकृष्णस्य पालनकर्त्री माता आसीत्। देवकी तु जन्मदात्री माता आसीत्, परन्तु यशोदा भगवतः श्रीकृष्णस्य पालनकर्त्री माता आसीत्। शोभनम् अतीव शोभनम्। अग्रिमः प्रश्नः अस्ति अनुभवस्य कृते। अनुभव त्वम् उत्तिष्ठ। अस्य उत्तरं देहि। प्रश्नम् अस्ति भगवतः श्रीकृष्णस्य अग्रजः कः आसीत्? भगवतः श्रीकृष्णस्य अग्रजः कः आसीत्? तस्य अग्रजस्य नाम कथय। अनुभवः कथयति भो गुरुदेव तस्य अग्रजस्य नाम बलराम आसीत्। भगवतः श्रीकृष्णस्य अग्रजः बलराम आसीत्। शोभनम् अनुभव अतीव शोभनम्। सर्वे छात्राः जानन्ति यत् भगवतः श्रीकृष्णस्य अग्रजस्य नाम बलराम आसीत्। अंशुमान् अग्रिमः प्रश्नः तव कृते। उत्तिष्ठ। प्रश्नम् अस्ति बाल्यावस्थायां तस्मै किं रोचते स्म? बाल्यावस्थायां तस्मै किं रोचते स्म? कथय। अंशुमान् उत्तिष्ठ। उच्चस्वरेण कथय। अंशुमान् कथयति भो गुरुदेव अहं न जानामि। तिष्ठ, त्वं तिष्ठ अंशुमान्। स्वास्तिक कथय। उत्तिष्ठ। शोभनम् अतीव शोभनम्। स्वास्तिक किं कथयति? स्वास्तिक कथयति बाल्यावस्थायां तस्मै कन्दुकक्रीडनं रोचते स्म। बाल्यावस्थायां तस्मै कन्दुकक्रीडनं रोचते स्म। गोचारणं रोचते स्म। शोभनम् अतीव शोभनं। दीप्तिः कथयति गोचारणं तस्मै रोचते स्म। कन्दुकक्रीडनं तस्मै रोचते स्म। गोचारणं तस्मै रोचते स्म। शोभनम् अतीव शोभनम्।
अग्रिमः प्रश्नः अस्ति शाश्वतस्य कृते। शाश्वत त्वम् उत्तिष्ठ। प्रश्नम् अस्ति बाल्यकाले खाद्यपदार्थेषु तस्मै किं रोचते स्म। बाल्यकाले खाद्यपदार्थेषु तस्मै किं रोचते स्म। कथय। शाश्वत कथय। शोभनम् अतीव शोभनम्। शाश्वतः कथयति भो गुरुदेव बाल्यकाले खाद्यपदार्थेषु तस्मै गोरसं रोचते स्म। नवनीतं रोचते स्म। नवनीतं गोरसम् अतीव रोचते स्म। गोरसं नवनीतम् अतीव शोभनः खाद्यपदार्थाः भवन्ति शरीरस्य कृते मानसिकविकासाय शारीरिकविकासाय। शोभनम् अतीव शोभनं शाश्वत। अग्रिमः प्रश्नः अस्ति साम्प्रतिके काले बालकेभ्यः किं रोचते। अतीव सुन्दरं प्रश्नम् अस्ति। उपयोगी प्रश्नः अस्ति। कथय। प्रश्नम् अस्ति साम्प्रतिके काले बालकेभ्यः किं रोचते। साम्प्रतिके काले बालकेभ्यः किं रोचते। कथय। अनुभूति त्वम् उत्तिष्ठ। कथय। साम्प्रतिके काले बालकेभ्यः किं रोचते। शोभनम् अतीव शोभनम्। अनुभूतिः कथयति भो गुरुदेव साम्प्रतिके काले बालकेभ्यः अखाद्यपदार्थाः यथा फास्ट फूड अतीव रोचते। साम्प्रतिके काले बालकेभ्यः फास्ट फूड अतीव रोचते। शोभनम् अतीव शोभनम्। परन्तु प्रियछात्राः फास्ट फूड स्वास्थ्यस्य कृते हानिकारकाः भवन्ति। शोभनं न खादनीयं। कथमपि न खादनीयं फास्ट फूड। अवगच्छ। शोभनम्। अग्रिमः प्रश्नः अस्ति फास्ट फूड स्वास्थ्यस्य कृते कीदृशाः भवन्ति। अस्य उत्तरं प्रथमम् एव मया दत्तं। फास्ट फूड स्वास्थ्यस्य कृते हानिकारकाः भवन्ति अत एव न खादनीयं। शोभनम् अतीव शोभनम्। अग्रिमः प्रश्नः अस्ति गीता ज्ञानं कस्य वाणी अस्ति। प्रश्नम् अस्ति अतीव महत्वपूर्णं प्रश्नम् अस्ति। गीता ज्ञानं कस्य वाणी अस्ति। कः छात्रः अस्य उत्तरं दास्यति। कथय। शोभनम् अतीव शोभनम्। उपमन्यु उत्तिष्ठ। कथय च। उच्चस्वरेण कथय। शोभनम् उपमन्युः कथयति गीता ज्ञानं भगवतः श्रीकृष्णस्य वाणी अस्ति। गीता ज्ञानं भगवतः श्रीकृष्णस्य वाणी अस्ति। भगवता श्रीकृष्णेन महाभारतयुद्धे गीताज्ञानं दत्तं। शोभनम् अतीव शोभनम्। उपमन्यु अतीव शोभनम्। अग्रिमः प्रश्नः धीमान् कृते अस्ति। धीमान् त्वम् उत्तिष्ठ। प्रश्नम् अस्ति गीताज्ञानं कस्मिन् ग्रन्थे निबद्धः। श्रीमद्भगवद्गीतायाः ज्ञानं कस्मिन् ग्रन्थे मूलरूपेण निबद्धः। सुरम्या त्वं कथय। उत्तिष्ठ। कथय। प्रश्नम् एकवारं पुनः गीताज्ञानं कस्मिन् ग्रन्थे निबद्धः अस्ति मूलरूपेण। शोभनम् अतीव शोभनम्। सुरम्या कथयति भो गुरुदेव गीताज्ञानं महाभारतग्रन्थे निबद्धः अस्ति। गीताज्ञानं मूलरूपेण महाभारतग्रन्थे निबद्धः अस्ति। वो महाभारतं कस्य रचना अस्ति। सर्वे छात्राः जानन्ति कस्य रचना अस्ति महाभारतं। शोभनं सर्वे छात्राः जानन्ति यत् महाभारतं व्यासस्य रचना आसीत्। व्यासस्य रचना अस्ति। अतीव शोभनम्।
अग्रिमः प्रश्नः अस्ति गीतायाः साररूपेण कः सन्देशः? गीतायाः साररूपेण कः सन्देशः? गीताज्ञानं तु महनीयम् अस्ति। गीतायां ज्ञानयोगं, कर्मयोगं, भक्तियोगं च बृहद्रूपेण, विस्तृतरूपेण निरूपितं भगवता कृष्णेन। परन्तु अत्र साररूपेण कथय। गीताज्ञानं कः छात्रः कथयिष्यति? शोभनं शोभनं श्रावणी कथयति। श्रावणी उत्तिष्ठ, उच्चस्वरेण कथय। उच्चस्वरेण। शोभनं श्रावणी कथयति भो गुरुदेव कर्मणि एव अधिकारः न फलेषु इति गीतायाः साररूपेण उपदेशः अस्ति, सन्देशः अस्ति। भगवता कृष्णेन कथितं गीतायां यत् कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। कर्मणि एव तव अधिकारः न फलेषु, फलस्य चिन्तां मा कुरु इति गीतायाः साररूपेण सन्देशः अस्ति सर्वेषां कृते। शोभनं शोभनं तिष्ठ तिष्ठ श्रावणी। अग्रिमः प्रश्नः अस्ति अस्य जीवनाय कीदृशी उपयोगिता? गीताज्ञानस्य कीदृशी उपयोगिता अस्ति मानवजीवनाय? कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। अस्य उपयोगिता मानवजीवनाय किम् अस्ति? कः छात्रः कथयिष्यति? मुदिता त्वम् उत्तिष्ठ कथय च। कथय, उच्चस्वरेण कथय। शोभनं मुदिता कथयति भो गुरुदेव अस्य जीवनाय बहु उपयोगिता अस्ति, महत्वपूर्णा उपयोगिता अस्ति। यत् कर्मणि एव अधिकारः फलेषु न इति सन्देशं प्राप्य जनः निश्चिन्तः भवति फलस्य कृते। यदा फलं न प्राप्नोति कोऽपि चिन्तायाः आवश्यकता न। ठीक है, शोकस्य अपि आवश्यकता न, दुःखस्य अपि आवश्यकता न, कर्मणि एव अधिकारः इति गीतायाः सन्देशः। शोभनम् अतएव मानवजीवनस्य कृते अतीव उपयोगिता अस्ति अस्य सन्देशस्य। मुदिता शोभनम् अतीव शोभनं तिष्ठ। अग्रिमः प्रश्नः अस्ति साम्प्रतिके वैज्ञानिक युगे गीतायाः का उपयोगिता? साम्प्रतिकं युगं वैज्ञानिक युगम् अस्ति। बहवः जनाः कथयन्ति, अधिकांशजनाः कथयन्ति यत् आधुनिके वैज्ञानिक युगे गीतायाः किम् आवश्यकता, गीताज्ञानस्य किम् आवश्यकता। परन्तु एतत् न शोभनं। गीतायाः आवश्यकता अद्यापि, यतः गीतायाः ज्ञानं सार्वकालिकम् अस्ति, सार्वदेशिकम् अस्ति। अवगतं? गीताज्ञानस्य सार्वकालिकं ज्ञानम् अस्ति गीताज्ञानं, सार्वदेशिकं ज्ञानम् अस्ति गीताज्ञानं, सार्वभौमिकं ज्ञानम् अस्ति गीताज्ञानम्। अतएव गीताज्ञानस्य सदा सर्वदा उपयोगिता भविष्यति। शोभनम्। अग्रिमः प्रश्नः अस्ति साम्प्रतिके वैज्ञानिक युगे भगवतः श्रीकृष्णस्य का उपयोगिता? अधिकांशजनाः कथयन्ति यत् भगवतः श्रीकृष्णः तु द्वापरयुगे अभवत्। साम्प्रतिके काले तस्य उपयोगिता का? परन्तु भगवतः श्रीकृष्णस्य उपयोगिता अपि सार्वकालिकी अस्ति, सार्वदेशिकी अस्ति, सार्वभौमिकी अस्ति। यतः भगवतः श्रीकृष्णस्य चरित्रम् अनुकरणीयं सर्वेषां कृते। शोभनम्। अंशुमान् त्वं कथय यत्
भगवतः श्रीकृष्णस्य का उपयोगिता साम्प्रतिके काले? कथय आराध्या त्वं कथय। शोभनम आराध्या कथयति भो गुरुदेव भगवतः श्रीकृष्णस्य उपयोगिता सार्वकालिकी अस्ति, सदा सर्वदा भविष्यति। यतः भगवतः श्रीकृष्णेन पर्यावरणस्य संरक्षणं कृतं स्वजीवने। इंद्रस्य प्रकोपात् रक्षितं गोकुलं व्रजमंडलम। शोभनम पर्यावरणस्य संरक्षणं कृतं। यमुनायाम् एकः विशाल नागः अस्ति, कालिया नाग। तस्य मर्दनं कृतं भगवतः श्रीकृष्णेन, यतः कालिया नाग जलप्रदूषणं प्रसारयति स्म। अतः भगवतः श्रीकृष्णेन पर्यावरणस्य संरक्षणं कृतं स्वजीवने पदे पदे। शोभनं शोभनं तिष्ठ आराध्या तिष्ठ। कोऽपि अन्यः छात्रः कथयितुं शक्यते? कथय भगवतः श्रीकृष्णस्य का उपयोगिता साम्प्रतिके काले? कथय। अनुपमा उत्तिष्ठ कथय। उच्चस्वरेण कथय। शोभनम अनुपमा कथयति यत् भो गुरुदेव भगवतः कृष्णस्य उपयोगिता सार्वदेशिकी अस्ति। यतः भगवता कृष्णेन धर्ममार्गे संचलनं शिक्षितं। धर्ममार्गे संचलनं शिक्षितं। धर्ममार्गम एव श्रेयस्करं सर्वेषां जनानां कृते। शोभनम अतीव शोभनम। तिष्ठ अनुपमा तिष्ठ। कोऽपि अन्यः छात्रः कथयितुं शक्यते? उत्तिष्ठ निस्सङ्कोचं कथय। अश्वत्थ उत्तिष्ठ कथय। कथय कथय। उच्चस्वरेण कथय। शोभनम अतीव शोभनम। अश्वत्थः कथयति भो गुरुदेव भगवता श्रीकृष्णेन स्वचरित्रेण प्रतिपादितं यत् किं खाद्यं किम अखाद्यं च अतीव शोभनम उत्तरम। पूर्वमेव मया कथितं यत् साम्प्रतिके काले बालकाः न अवगच्छन्ति यत् किं खाद्यं किम अखाद्यम अनुकरणीयं भविष्यति। तस्य उपयोगिता सार्वकालिकी सार्वदेशिकी सार्वभौमिकी च अस्ति। तस्य गीताज्ञानस्य अपि उपयोगिता सदा सर्वदा भविष्यति। अद्य भगवतः श्रीकृष्णस्य जन्मदिवसम् उपलक्ष्य सुन्दरं शोभनं संस्कृतसम्भाषणं सञ्जातम्। अस्य कृते सर्वे छात्राः धन्यवादार्हाः।